हेलो हेलो क्षेम स्थैर्य विजय आयु उद्योगे व्यवसाये यश कीर्तिलाभ प्राप्त्यर्थं मन इच्छित मनोकामना परिपूर्णता सिद्ध्यर्थं अद्य आषाढी एकादशी तन्निमित्तेन दुग्ध धारेण अभिषेकाख्यं कर्म करिष्ये मागते माई विनायकं गणपतिं देवम् आवाहयाम्यहम् साङ्गं सपरिवारं सायुधं सशक्तिकम् आवाहयामि महागणपते नमः ध्यायामि भूर्भुवः महागणपते नमः आसनस्थाने अक्षतान् समर्पयामि ॐ भूर्भुवः महागणपतये नमः पादयोपाद्यं समर्पयामि ॐ भूर्भुवः महागणपते नमः अर्घ्यं समर्पयामि ॐ भूर्भुवः महागणपतये नमः आचमनीयम् समर्पयामि ॐ भूर्भुवः महागणपतये नमः स्नानं समये स्नानान्ते आचमनीयम् समर्पयामि ॐ भूर्भुवः महागणपतये नमः वयस्नानं समर्पयामि ॐ भूर्भुवः महागणपतये नमः वयस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्तरेण आचमनीयम् समर्पयामि सकलभुजार्थे नमस्कारान् समर्पयामि ॐ भूर्भुवः महागणपतये नमः नदीस्नानं समर्पयामि नदीस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि
शुद्धोदकस्नानानन्तरणा च मुनियं समर्पयामि। ॐ भूर्वस्वामहागणपतये नमः। घृतस्नानं समर्पयामि, घृतस्नानानन्तरणा शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानानन्तरणा च मुनियं समर्पयामि। ॐ भूर्भुवस्वः महागणपतये नमः। मधुस्नानं समर्पयामि, मधुस्नानानन्तरणा शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानानन्तरणा च मुनियं समर्पयामि। सकलभुजार्थे नमस्कारान् समर्पयामि। ॐ भूर्भुवस्वः महागणपतये नमः। शर्करास्नानं समर्पयामि, शर्करास्नानानन्तरणा शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानानन्तरणा च मुनियं समर्पयामि। सकलभुजार्थे नमस्कारान् समर्पयामि। कर्पूरैलासमायुक्तं सुगन्धितद्रव्यं गन्धोदकं मया दत्तं स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवस्वः महागणपतये नमः। गन्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, आचमनीयं समर्पयामि। ॐ भूर्भुवस्वः महागणपतये नमः। पूर्वभुजपरिपूर्णार्थे गन्धाक्षतपुष्पं समर्पयामि। ॐ महागणपतये नमः। हरिद्रां कुङ्कुमं सौभाग्यद्रव्ये समर्पयामि। श्रीमन्महागणाधिपतये नमः। पूजार्थे ऋतुकालोद्भवपुष्पपत्राणि समर्पयामि। श्रीमन्महागणाधिपतये नमः। धूपं समर्पयामि। श्रीमन्महागणाधिपतये नमः। दीपं समर्पयामि। श्रीमन्महागणाधिपतये नमः। नैवेद्यं समर्पयामि। प्राणाय नमः। आपनाय नमः। व्यानाय नमः। उदानाय नमः। समानाय नमः। ब्रह्मणे नमः। नैवेद्यमते प्राशनादेवानीयं समर्पयामि। प्राणाय नमः। आपनाय नमः। व्यानाय नमः। उदानाय नमः। समानाय नमः। ब्रह्मणे नमः। उत्तराभोजनं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, मुखप्रक्षालनं समर्पयामि, आचमनीयं समर्पयामि। करोदवर्धनार्थे चन्दनं समर्पयामि। श्रीमन्महागणाधिपतये नमः। मुखवासार्थे भूगीफलताम्बूलं सुवर्णपुष्पार्धदक्षिणां समर्पयामि। श्रीमन्महागणाधिपतये नमः। नमस्कारं समर्पयामि। हे हे रम्भतमे ह्य हि अम्बिका त्रिम्बकात्मजा सिद्धिबुद्धिदक्रचतुर्भवैकबुद्धा। श्रीमन्महागणाधिपतये नमः। मन्त्राक्षतान् समर्पयामि, नमस्करोमि। अनेन कृतमञ्जामृतपूर्वाराधनेन महागणपते प्रीयताम्। सहना भवतु, सहन भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं ततोमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं कर्तासि, त्वमेव केवलभर्तासि, त्वमेव सर्वं कलिदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। हृदं वच्मि, सत्यं वच्मि, अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवधातारम्, अवधातारम्, अवानुजानमोचिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि वाहि सुमन्तात्। त्वमानन्दमयः, त्वमानन्दमयः, त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादिज्योतिः, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदन्वत्तो जायते, सर्वं जगदन्वत्तस्तिष्ठति, सर्वं जगदन्वैलमेष्यति, सर्वं जगदन्वै प्रत्येति। त्वं भूमिरापोन्दनो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्तोत्रनित्यम्, त्वं शक्तित्रयात्मकः, वायुनित्यम्, त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वमिन्द्रमास्त्वं ब्रह्मपूर्वस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरधरः अर्धेन्दुरसितं तारेण रुद्धम् एतत्तमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चात्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैषा गणेश विद्या गणकर्षिः निजहृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुरहस्तं पाशमं कुशधारिणं रतञ्जवृतवस्तैर्विव्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासजं रक्तगन्धादिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुगमिनं देवं जगत्कारणमच्युतं आविर्भूतं च दृढ्यात् प्रकृतये पुरुषात्परम् एवं ध्यायति यो नित्यं सयोगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते सहस्रम्बोधराय ऐकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदर्वशीर्षयोधिते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वतः सुखमेतते समन्यमहाभावात्मोच्यते सायमधि यानो दिवसकृतं पापं नाशयति रात्रधि यानो रात्रिकृतं पापं नाशयति सायं रात्रप्रयुञ्जानो अपापो भवति सर्वत्राधि यानोपविघ्नो भवति धर्मार्थकाममोक्षञ्च विन्दति इदमधर्मजीर्षमशिष्यायन देयम् योजति मोहाद्दास्यते सभाभियान्भवति सहस्रावर्तनात् यय्यङ्गाममधीते कण्डमनेन साधयेत् अनेन गणपतिमभिचिञ्चति सभाग्ने भवति चतुर्ध्यामरश्नञ्जपति सविद्यावान् भवति इत्यथवर्णवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेति कदाचनेति यो दूर्वाङ्कुरैरजति स वै श्रवणोपमो भवति यो लाजैरजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति समाञ्जितफलमवाप्नोति यस्साज्यसमिद्भिर्यजति स सर्वल्लभते स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वे भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात्रमुच्यते महादोषात्रमुच्यते महापापात्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति एवं वेद यद्युपनिषद सहनाभवतु सहन भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्माभिद्विषावैः ॐ शान्ति शान्ति शान्तिः अमृताभिषेकोऽस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु प्रतिष्ठा सर्वदेवानां मित्रा वृणदमिता प्रतिष्ठान्ते गरम्यत्र मण्डले देवते सह श्रीमन्महागणाधिपतये नमः स्वप्रतिष्ठितम् अस्तु सर्वभूषादिके लोमे लोकलज्जा निवारणे मयोपवाचदभ्यं वाससे प्रतिगृह्यतां श्रीमन्महागणाधिपतये नमः वस्त्रं समर्पयामि देवदेव नमस्ते सूत्रहिमां भोजाग्रहात् ब्रह्मसूत्र सोत्तरीयं ग्रहाणगणनायक श्रीमन्महागणाधिपते नमः यज्ञोपवीतं समर्पयामि वस्त्रयज्ञोपवीतान्ते आचमनीयं समर्पयामि श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यौ सुमनोहरम् विलेपनं सर्वश्रेष्ठ चन्दनं प्रतिगृह्यतां श्रीमन्महागणाधिपतये नमः विलेपनार्थे चन्दनं समर्पयामि अक्षता शुण्डला शुभ्रा कुमकुमेन विराजिताः मया निवेदिता भक्त्या ग्रहाण परमेश्वर श्रीमन्महागणाधिपतये नमः लङ्करणार्थे अक्षतां समर्पयामि श्रीमन्महागणाधिपतये नमः ऋद्धिसिद्धिभ्यः नमः हरिद्रां कुङ्कुमं सौभाग्यद्रव्ये समर्पयामि श्रीमन्महागणाधिपतये नमः पूजार्थे ऋतुकालोद्भव पुष्पाणि समर्पयामि पत्राणि समर्पयामि अङ्कुराणि च समर्पयामि श्रीमन्महागणाधिपतये नमः धूपं समर्पयामि श्रीमन्महागणाधिपतये नमः दीपं समर्पयामि श्रीमन्महागणाधिपतये नमः नैवेद्यं समर्पयामि ङ्गृहाण परमेश्वर प्राणाय नमः पानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः ब्रह्मणे नमः नैवेद्यमध्ये प्राचीनार्थे पानीयं समर्पयामि प्राणाय नमः पानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः ब्रह्मणे नमः उत्तराभोजनं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि आचमनीयं समर्पयामि करोदवर्धनार्थे चन्दनं समर्पयामि श्रीमन्महागणाधिपतये नमः मुखवासार्थे भोगीप्रदाम्बुलं समर्पयामि सुवर्णपुष्पार्थे दक्षिणां समर्पयामि फलं समर्पयामि श्रीमन्महागणाधिपतये नमः प्रदक्षिणार्थे नमस्कारं समर्पयामि नमस्कारं समर्पयामि हे हे रमत्तुमे ये हि अम्बिका त्रिमगात्मज सिद्धिबुद्धि तद्रक्ष सर्वलोकैकपूजित श्रीमन्महागणाधिपतये नमः मन्त्रपुष्पं जलयं समर्पयामि नमस्करोमि विघ्नान्नाशय मे सर्वान्नाशाय भुजान्प्रसादिनकार्याणि सर्वाणि अकरोम्यहं शत्रूणां बुद्धिनाशोऽस्तुमित्राणां उदयं करो इति विद्याविदेवेश प्रणिपद्य पुनः पुनः वन्देऽहं श्रीगणेशं विद्याश्रीसुखदायकं विघ्ननाशाय कार्यादौ यौधैर्वे विरपि पूजितः
श्रीमद महागणाधिपतये नमः प्रार्थनां समर्पयामि अनेन कृतपूजनेन तेन श्री महागणपतिः प्रीयताम् मङ्गलमूर्तिमूरया नमो भगवते वासुदेवाय हृदयाय नमः नमो भगवते वासुदेवाय शिरसे नमः नमो भगवते वासुदेवाय शिखायै नमः नमो भगवते वासुदेवाय कवचाय नमः नमो भगवते वासुदेवाय नेत्रत्रयाय नमः नमो भगवते वासुदेवाय अस्त्राय नमः कलशस्य मुखे विष्णुकण्ठे रुद्रसमाजितः मूले तु रजो ब्रह्म मध्यमा द्रुग्णास्पृताः कुक्षौदुदागर सर्वे सप्तदेवावसुन्दरा ऋग्वेदोधयजुर्वेदसमवेद यतृणः अङ्गैषयिताश्रय कलशुन्दुसमाजृताः त्रिगायत्रिजाविद्रिजान्तिपुटीकृता आयान्तु ते भुजार्थं कृतकर्काः गङ्गे च मने च भूकुतापरि सरस्वती नर्मदे सिन्धुकावेरिजलेऽस्मिन् सन्निधिं कुरु कलशे गङ्गादितीर्थानि आवायामि कलशाश्रितवरुणाय नमः गन्धाक्षितपुष्पं समर्पयामि शङ्खाय नमः सकलोपचारार्थे चन्दनपुष्पं समर्पयामि आगमार्थं तु देवानां गमनार्थन्तरक्षसां गुर्वे घण्टारवन्दत्र देवतावानिलक्षणाम् घण्टिकादेव्यै नमः गन्धाक्षतपुष्पं समर्पयामि भूदीपब्रह्मरूपस्वं ज्योतिषां प्रभुरव्ययः आरोग्यं ते पुत्राौ च सर्वार्थौ च प्रे च मे दीपदेवताभ्यो नमः गन्धाक्षतपुष्पं समर्पयामि अपवित्रापवित्रो वा सर्वावस्थाङ्गतोऽभिवाय स्मरेत्पुण्डरीकाक्षं जवायाभ्यन्तरौजुः आत्मानं पूजासंभारान् संप्रोक्षयेद् अथ ध्यानम् नमः पण्डरनेथाय भीमादिनिवासिने रुक्मिणेः प्राणनाथाय विठ्ठलाय नमो नमः महायोगपीठे तटे भीमरथ्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः ध्यायामि ध्याये ध्यानार्थे अक्षतान् समर्पयामि आगच्छ देवदेवे च तेजो राशे जगत्पदे क्रियमाणा मया पूजां ग्रहाणि सरसत्तम श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः अवाहयामि नानारत्नसमायुक्तं कार्तस्वरविभूषितम् आसनं देवदेवेश प्रीत्यर्थं प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः आसनं समर्पयामि पाद्यं ग्रहाणि देवेश सर्वक्षेम समर्थवो भक्त्या समर्पितं देव लोकनाथ नमोऽस्तुते श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः पाद्यं समर्पयामि नमस्ते देवदेवेश नमस्ते धरणीधर नमस्ते जगदाधार रिघ्यं न प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः रिघ्यं समर्पयामि कर्पूरवासितं दोयं मन्दाकिन्यासमारदाम् आजमिताञ्जगन्नाथ मया दत्तविभक्तितः श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः आजमनीयं समर्पयामि गङ्गा सरस्वतीरेव पयोष्णी नर्मदाजलैः स्नापितोऽसि मया देव तथा शान्तिं कुरुष्व मे श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः स्नानं समर्पयामि स्नानान्ते आचमनीयं समर्पयामि स्नानकाले पञ्चामृतैः स्नपयिष्ये कामधेनु समुद्भूतं देवर्षि पितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः पयस्नानं समर्पयामि पयस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धोदकान्ते आचमनीयं समर्पयामि सकलोपचारार्थे नमस्कारं समर्पयामि चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं दधे स्नानार्थं ते प्रयच्छामि ग्रहाण परमेश्वर श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः दधि स्नानं समर्पयामि दधिस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्तरेण आचमनीयं समर्पयामि सकलोपचारार्थे नमस्कारं समर्पयामि आज्यौ सुराणामाहार आज्यै यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि
शुद्धो दकस्नानांतरेणाचमनीयं समर्पयामि सकलोपचारार्धे नमस्कारं समर्पयामि सर्वौषधिसमुत्पन्न पीयूषसदृशं मधु स्नानार्धन्ते प्रयच्छामि ग्रहाण परमेश्वर श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः मधुस्नानं समर्पयामि मधुस्नानांतरेण शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानांतरेण आचमनीयं समर्पयामि सकलोपचारार्थे नमस्कारं समर्पयामि इक्षुदण्डसमुद्भूतं दिव्यशरकरया हरिं स्नापयामि सदा भक्त्या प्रीतो भव सुरेश्वर श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः शर्करास्नानं समर्पयामि शर्करास्नानान्तरेण शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्तरेण आचमनीयं समर्पयामि सकलोपचारार्थे नमस्कारं समर्पयामि कर्पूरैलासमायुक्तं सुगन्धिद्रव्यसंयुतं गन्धोदकं मया दत्तं स्नानार्थं प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः गन्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि आचमनीयं समर्पयामि काश्मीराकरकस्तूरीकर्पूरमलयान्वितम् उद्वर्तनं मया दत्तं स्नानार्थं प्रतिगृह्यतां श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः माङ्गलिकस्नानं समर्पयामि शुद्धोदकाचमनीयं समर्पयामि श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः विलेपनार्थे चन्दनं समर्पयामि अलङ्करणार्थे अक्षतां समर्पयामि हरिद्रां कुङ्कुमं सौभाग्यद्रव्ये समर्पयामि श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः पुष्पाणि समर्पयामि तुलसीपत्राणि च समर्पयामि श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः धूपं समर्पयामि दीपं समर्पयामि श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः नैवेद्यं समर्पयामि प्राणाय नमः अपानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः ब्रह्मणे नमः नैवेद्यमध्ये प्राजनार्थे पानीयं समर्पयामि प्राणाय नमः अपानाय नमः व्यानाय नमः उदानाय नमः उत्तराभूषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि आचमनीयं समर्पयामि करोद्वर्धनं समर्पयामि श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः मुखवासार्थे भोगिफलदाम्बूलं समर्पयामि सुवर्णपुष्पार्थदक्षिणां समर्पयामि फलार्थे भोविजफलं नारिकेलफलं समर्पयामि नमः पंडरनाथाय भीमादिनिवासिने रुक्मिणे प्राणनाथाय विठ्ठलाय नमो नमः श्रीविठ्ठल रुक्मिणीदेवताभ्यो नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि कृतेन पञ्चामृतपूर्वाराधनेन विठ्ठल रुक्मिणे प्रियेताम् निर्माल्यं विसृज्य अभिषेकं कुर्यात् जिदन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन सुब्रह्मण नमस्ते सो महापुरुष पूर्वज नमो हिरण्यगर्भाय प्रधानाव्यक्तरूपिणे नमो वासुदेवाय शुद्धज्ञानस्वरूपिणे देवानन्दानवानां च सामान्यमसदैवदां सर्वदा चरणद्वन्द्व व्रजामि शरणं तव एकस्त्वमसि लोकस्य स्रष्टा स्वभारकस्तथा अध्यक्षशानुमन्ता च गुणमाया समावृतः संसारसागरं घोरमनन्दं क्लेशवाजनं त्वामेव शरणं प्राप्य निस्तरन्यमनेषिणः नदे रूपं न चाकारो नायुधा निजास्पदं तथापि पुरुषाकारो भक्तानन्दं प्रकाशसे नैव किञ्चित् परोक्षं तेन प्रत्यक्षोऽसि कस्यचिद् नैव किञ्चित् सिद्धं तेन च सिद्धोऽसि कस्यचिद् कार्याणां कारणं पूर्णौ वचसा वाचमुत्तमं योगिनां परमासिद्धि वदन्ति परमो विदः अहं भीतोऽस्मि देवेश संसारेऽस्मि भयावहे त्राहि मां पुण्डरीकाक्ष न जाने शरणं वरं कालेष्वपि च सर्वेषु दिक्षि सर्वासु चाच्युत शरीरेऽपि गतौ चापि वर्तते मे महद्भयं त्वत्पादकमलादन्यन्नमे मान्त्रेष्वपि निमित्तङ्कुलशस्यास्ति येन गच्छामि सद्गतिं विज्ञान यदि प्राप्त यदि ज्ञानमर्जितं जन्मान्तरेऽपि मे देव मा भूतस्य परीक्षया दुर्गदापि जातायां धनगते सर्वतिर्मम यदिनाथं च विन्देयं दावदासेजदा कामसंयुक्तं मम ते पादयोचितं काम एव वैष्णवन्द्वन्द्वो सर्वजन्मसुकेवलं पुरुषस्य हरे सूक्तं स्वर्गं धन्येजस्करम् आत्मज्ञानमिदं पुण्यं योगज्ञानमिदं वरम् इत्यमुनया स्तुत्या स्तुत्वादेवञ्जनार्दनं किं करोऽस्मिति चात्मानं देवायैव निवेदयेत् सुरास्तोमभिञ्जन्तो ब्रह्मविष्णुमहेश्वराः
वासुदेवो जगन्नाथ सदा संकर्षण विभु प्रद्युम्न शानुरुद्धश्च भवन्तु विजयायते आखण्डलोक निर्भगवान् नभो वै नरते सदा वरुण पवन शैव धनाध्यक्ष शिव ब्रह्मणा सहिता सर्वे दिक्पाला पांडुदे सदा कीर्तिर्लक्ष्मीधा पुष्टि श्रद्धा क्रियामति बुद्धिर्लज्जा भूषान्ते कान्ते सृष्टि सुमात्रः एता स्वामी विन्यन्दु देववत्य समागताः आदित्य शिन्द्रमा भूमो बुधजीव सितारकजाः ग्रह स्वामी विन्यन्दु राहुकेतु चतुर्विधाः देवदानव गंधर्वा यक्ष राक्षस बंदगाः सुषयो मनोगावो देवमात्रयेव च देवपत्न्यो द्रुमानाका दैत्याशाप जरसंगणाः अस्त्राणि सर्वशस्त्राणि राजानो वाहनानि च औषधानि च रत्नानि कलश्च वयवाशये सरिधसाङ्गराशयला जीर्वाणि जलदानदाः एते तपाम भिषिञ्जन्तु सर्वकामार्थसिद्धये ॐ सहस्र शीर्षापुरुष सहस्राक्ष सहस्रपाद सभूमिः विश्वतो भृतपाद्यधिष्ठदशाङ्गुलम् पुरुषे वेदौ सर्वैयदभूतैयच्च भव्यम् उदामृतत्वस्येजानो यदन्नेनाधिरोहति एतावानस्य महिमादो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्दौदयेत्पुरुषः पादोऽस्येह भवद्गुणाः ततो विश्वं व्यक्रामत्साशनानशने अभि तस्माद् विरळ जायत विराजोऽधिपुरुषः स जातो अतिहरिच्य तपश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषादेवा यज्ञमतन्मदा वसन्तोऽस्यासीदाज्यं ग्रीष्मैत्म शरद्धविः तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रदः तेन देवायजन्तसाध्यर्षयश्चये तस्माद्यज्ञात् सर्वहुतः संहृतं वृषदाज्यं पशून्दाश्चकरे वायव्यानारण्यान् ग्राम्याश्चये तस्माद्यज्ञात् सर्वहुतरुच सामानयज्ञिरे छन्दाजयज्ञिरे तस्माद्यजस्तस्मादजायत तस्मादश्वाजायन्त एकेचोभयादतः गावो यज्ञिरे तस्माच्चातावयाः यत्पुरुषौ यदधिधाव्यकल्पयन् मुखङ्गमस्य गौ बाहू गौरुपादाच्यते ब्राह्मणो स्वयमुखमासीत् बाहुराजन्यकृतः ऊरु तस्य यद्वैषः पदव्याशूद्रो जायत चन्द्रमामनसो जातश्चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्यासीदन्तरिक्षौ ज्येष्णोद्यौ समवर्तत पदभ्यां भूमिर्दिशश्रोत्रात्तथा लोकावकल्पयन् सप्तास्यासन् परिधयस्ति सप्त समिध कृताः देवा यद्यज्ञन्दन् वानाबध्नन् पुरुषं भजम् यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः ओमिरण्यवर्णाभरणे सुवर्णरजतस्रजाम् चन्द्राभिरणमयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीं मनपकामिनीं यस्याभिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अशवपूर्वावृतमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीरमा देवी जुषदाम् कांसोऽस्मिताभिरण्यप्राकारामारद्राञ्जुनन्दीं तृप्तान् दर्पयन्तीं पद्मे सिदां पद्मवर्णान्तामिहोपवये श्रियं चन्द्राम्रभासाय स साज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमेव शरणमहं प्रपद्ये लक्ष्मीर्मेन शतान्दवावृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदमिल्वः तस्य फलानि तपसानि धन्वायान्तरायाश्च बाह्या अलक्ष्मीः उभयतुमान् देवसख कीर्तिश्च मणिदासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे चत्विभासामलाञ्जेष्ठामलक्ष्मीन्नाशयाम्यहम् अभूरिमसमृद्धिञ्च सर्वान्निर्णद मे गृहात् गन्धद्वारान्धराधर्षान् नित्यपुष्टाङ्गरीषणीम् ईश्वरीयौ सर्वभूतानां दामियोपौभये श्रियम्
Chandra Manasangandha Manasakama Godevaja Satyamashimahi Pashuna Rupamandasya Maheshri Shrayathaya Shaha Karadamena Prajabhuta Mayasambhava Karadama Shriyau Vasayame Gole Madaram Madamalinim Papas Rajantas Nikthani Chikalita Vasamegrihe Nicha Devi Madarau Shriyau Vasayame Gole Aradraya Karani Vyashtyo Suvarname Mamalinim Surya Viranamayim Lakshmin Jadavedo Mavaha Aradram Bushkaranim Bushtim Bingalam Padamamalinim Chandram Chandram Viranamayim Lakshmin Jadavedo Mavaha Tam Mavaha Jadavedo Lakshmin Manabagaminim Yasya Viranyam Prabhu Tangabo Dasyoshvan Vinde Yambarushanaham Yashya Jai Prayato Bhutva Juhuyadda Jamanabaham Suktam Manjada Chara Janja Shri Kamasa Tadanja Veda Padma Nane Padma Uru Padma Akshi Padma Sambhave Tanme Bhajasi Padma Akshi Yena Saukya Labhamyaham Ashvadayai Godayai Dhanadayai Mahadhane Dhanam Melabhadan Devi Sarvagama Ushchadehime Padma Nane Padma Vipadma Padre Padma Priye Padma Dalaya Takshi Vishwamanor Gule Tvatpada Padabham Mahi Sannidhastva Putra Bhutranda Nandhanyam Hastya Shubhadi Kaberatham Prajanam Bhavasi Mata Ayushmandam Kurodume Dhanam Agnir Dhanav Vayur Dhanav Suryo Dhanav Vasu Dhanam Indro Brihaspatir Varanam Dhanam Astume Vainate Yasomam Vivasomam Vivatvratraha Somannanasya somino mayyannadadu sominaha Nakrodho najamat sariyallalobho najubhamati Bhavandikrata munyanam bhaktana avjri sukkanja veda Sarasijinlaye sarojahaste dhavalatarausha gandhamalya shobhe Bhagavati harivallabhe manodne tribhuvanabhuti kariprasida mayyam Vishnu Patnim Kshaman Devim Madhavim Madhava Priyam Lakshmim Priyasakim Devim Namamyachyata Vallabham Mahalakshmi Chavidamahe Vishnu Patni Chadhimahi Tanno Lakshmi Prajodayato Shrirvarajasvama Yushyamarogyama Vidhachopamanam Mahiyate Dhanyan dhanam vashumbahu putra labham Shadasau vatsaran dhirghamayuhu Om Vishnu nukau viryane prabojaya paradivadiyumirajausi Yoskavayaduttarau sadasau vijakramanastre dorugayaha Pratad Vishnustavate viryena mruguna-vimakucharogirishtaha Yasa yore jutrija vikramane shvadikshiyanti bhuvanani vishva Pravishna vejujame dumanama girikshadaurukaya yavrishne Yaidandir kambraya dausadastameko vimametri viritpadevi Yasyadri purna madhuna padanyakshi yamana svadhyamadamdi Yautri dhatu prithivim tadyame ko dadhar bhuvanani vishva Tadasya prabhimpadho asayannaro yatra devaya vomadamdi Urukramasya saibandhu ritta vishno pade parame madhva utsaha Tava vastu anyashumasika madhyaya taraga bhubhuri jrungaya saha अत्राहत दुर्गायस्य प्रश्नपरमंबदमवभाद प्रभपान्दमन्दसोधियायते महेशुराय विष्णवेचार्जदा निबरवदानामदाभ्यामहस्तस्तदुर्वदेवसाधुना द्वेषमित्ताजमरणौजमेवदोरिन्द्रा विष्णुस्तपावामृष्यति Yamaradhyaya pradidhiyamanamit rugayo jivase Dvaidasya kramane svaradrisho vigyaya maradyo varanyati
प्रदीयमस्य न किरादधरषति वयश्च न पदयन्तपददृणाः चतुर्भिः साकं न वदञ्जनामभिश्चकरन्न वृत्तौ व्यदेव्रवी विपद बृहच्छरीरो विमानरुगवाभिरयुवा कुमारः प्रत्येत्याहवम् भवामित्रो न सेव्यो कृतासोतिर्विभूतद्युम्नैव याहु सप्रथाः अधा ते विष्णो विदुषा चिदर्ध्य स्तोमो यज्ञश्राद्यो हविषमदा यपूर्याय वेदसेन वेदमयुज्याय विष्णवेदाजति यो जातमसमहितोमहि प्रवत्सेदुजरवोभिरज्यन्त्यदभ्यजसद नमस्तोतारपूर्व्यै यथा विदरतस्य गर्भञ्जनुषा विवरदन आस्यो जानन्तो नाम चिद्विभक्तनमहस्ते विष्णो सुमतिं भोजामहे तमसय राजा वरुणसमश्विना क्रतुसजन्नमारुदस्य वेदसाः दाधार दक्षमुत्तममहरविदौ व्रजञ्च विष्णुःसखी वा बुपूर्णते आयो विवाय स जथाय दैव्य इन्द्राय विष्णुःसुकृते सुकृत्तरः वेदाजिन्वत्त्रिशतस्तार्यमृतस्य भागे यजमानमभजत तव श्रिये मरुतो मरजयन्तर्द्रयत्तेजनियमितारोचित्रम् पदयद् विष्णोरूपमन्निधाहितेन पासि गुह्यन्नामगुणाम् सर्वाङ्करमणा समिषाहि नोमीन्द्रा विष्णोपससपारे अस्या जुषेता यज्ञन्द्रवीणम् च दत्तमरिष्टयेन पदेभिः पारयन्त या विश्वासाञ्जलितारामतीनामिन्द्रा विष्णो कलशा सोमधाना प्रवाङ्गिरश्यस्य माना बन्धो प्रस्तो मासो गीयमाना स्वर्गैः इन्द्रा विष्णु मदपती मदा नामा सोमय्या चन्द्रवीणो दधाना सौवामन्यन्त्वक्त्वभिरं मतीनासौ स्तोमासस्य मानासोक्तैः आवामशवासोऽभिमातिजाः इन्द्रा विष्णु सधमादो वहन्तु जुषेधा विषवाहव नामतीनामुपब्रह्माण शृणुतं गिरो मे इन्द्रा विष्णु तत्पनयायौ वाव सोमस्य मदौरुचक्रमाधे अकरोणुतमन्तरिक्षौ वरीयो प्रददञ्जीवसे नो रजांसे इन्द्रा विष्णु हविषा वाग्वृधानाग्राद्वाना नमसारातहव्या कृता सुधीद्रवीणं दत्तमसमे समुद्रस्तः कलशः सोमधानाः इन्द्रा विष्णु पिबधं मदभो अस्य सोमस्य दशराजठनं वृणेदाम् आवामन्धाज्यमधिराण्यगमन्नुपब्रह्माण शृणुत भवं मे उभाजिज्ञे दुर्नपराजये तेन पराजज्ञे कतरश्च नैनोः इन्द्रश्च विष्णो यदपसप्रधेदान्त्रेधा सहस्रौ वितदैरयेताम् त्रयतन्वा प्रधाननते महिष्णुवन वैष्णवन्ते उभे ते विदमरजसि पृथिव्या विष्णो देवतवम्बरमसि यो वित्से नदे विष्णो जायमानो न जातो देवमहिम्नः परमन्तमाप उदस्तवनानाकमृषभं बृहन्तं दादरध प्राजे ककुभं पृथिव्याः इरावतीतेनुमतिः भूतौ सूयवसिनि मनुजे दशसया व्यस्तवनारोदसि विष्णवे ते दादरतो पृथिवीमभितो मयूखैः उरुयज्ञाय जगदुरलोकञ्जनयन्ता सूर्यमुषा समग्निम् दासस्य चिदुपृशस्य माया जगन्नरापृतनाज्येषु इन्द्रा विष्णु द्रुविदाशम्बरस्य नवपुरो नवदिञ्जष्णतिष्ठम् शतवर्जनसहस्रञ्च सागवतो अप्रत्यसूरस्य वीरान् इयं मनीषा बृहति बृहन्तोरुक्रमातवसा वर्धयन्ति रे वाव स्तोमौ विदधेषु विष्णोऽपिन्वतमिषो व्रजनेष्विन्द्र वषडदे विष्णवाजाग्रोणो मिधनवे जिषस्वशपिविष्टहव्यम्
वरधन दत्वा जुष्टतयो गिरो मे योयम् वात स्वस्तिभिः नूमरतो दयते जनिषदियो विष्णवौरगाया यदाशत प्रयसद्राजामनजायजादयेदावन्दन्नर्यमाभिवासाद त्वो विष्णो सुमदिव विश्वजं न्याम प्रयुतामेव यावोमदिन्दाः परचोयता न सविदस्य भूरेरश्वावद पुरश्चन्द्रस्य रायः त्रिर्देव पृथिवीमे जयेता विजग्रमे चतुर्ज संहित्वा प्रविष्णुरस्तु तव सस्तवीयान्द्वेषौ यस्य सवीरस्य नाम विजग्रमे पृथिवीमे जयेताङ्क्षेत्र य विष्णुर्मनोजयदजस्यन् ध्रुवासो अस्य गीरयो जनासौ रक्षतयो स जनीमा चकार प्रदत्ते अद्य शेपिवेष्टनामार्यशौ सामि वयुनानि विद्वान् तन्त्वा गृणामि तव समतौ यान् क्षयन्नमसि रजसा परागे किमित्ते विष्णो परिचक्षं भूत्प्रयदव भक्षे शेपिवेष्टो अस्मि मा वरपो अस्मदपगो एतद्य धन्यरूप समिदे बभूता वजडदे विष्णवासा कृणोमि धनमे यशस्वजपिविष्टहव्यं वरधन् दत्त्वा सुष्ठुतयो गिरो मे योऽयं वात स्वस्तिभिः सदा नः ओमस्य वामस्य बलिदस्यो दस्तस्य भ्राता मध्यमो अष्ट्यश्नाः हृदयो भ्राता कृतभ्रष्टोऽस्यात्रा पशद् विश्वतयो सप्तपुत्रं सप्तयञ्जन्तिरथमेको चक्रमेको अश्वो वत्सप्तनाम त्रिनाभि चक्रमनर्भयतरे मा विश्वा भुवनादिदस्तुः इमौ रथमध्ये सप्तदस्तु सप्तचक्रव सप्तव हन्त्यश्वाः सप्तसुसारोऽभिसन्न वन्दे यत्र गवान् निहिता सप्तनाम कोदोदर्श प्रथमञ्जाय मानवस्तनवन्त यदनस्ता विभरति भूम्या सुरसुरोगास्मात् क्वस्वित् कोपितवासमुपगात् पृष्टो मे यद पाकः पृच्छामि मनसा वेजानन्देवानामेनानिहितापदानि वत्से वश्केदि सप्तदन्तून् विदध्नरे कवय ओतवाहु अचेकितवाञ्चिकिदुषश्चत्र कवीन् पृच्छामि विद्मनेन विद्वान् व्यस्तस्तम्भझलि महारजास्य जस्य रूपे किमपि सविधेकम् इह ब्रवीत्वयी मङ्गवेदास्य वामस्य निहितं बध्वेः शीर्ष्णः क्षीरन्दूरते गावोऽस्य वव्रिवसाना उदकं पदाभूः माता पितरमृता भो भजदीत्यग्रे मनसा सव्य जगमे साभि भत्सुरगर्भरसान् विद्धानमस्वन्दैदूपवागमीयुः युक्ता माता सेद्धुरदक्षिणाया तिष्ठति गर्भो व्रजनीष्वन्दः अमीमेद्वत्सोऽनुगाम पश्यद्विश्वरूप्यान्दृशय जनेषु तिसृो मातृश्रीन् पितॄन् बिभ्रदेक ऊर्ध्वस्तस्थौ नेमवग्लापयन्ति मन्द्रयन्ते दिवो मुष्य पृष्ठे विश्वविदौ वाचम विश्वमिन्वाम् द्वादशारन्नहितज्जराय वरवरति चक्रं भरिद्यामृतस्य आपुत्र अग्निमिथुनासो अत्र सप्तशतानि विंशतिश्च दस्तुः पञ्चपादं पितरन्द्वादशाक्रन्दिवाहुः परेऽर्थे पुरीषिणम् अथे मे अन्यौ परे विचषणौ सप्तचक्रे षडरमाहुः पञ्चारे चक्रे परिवर्तमाने तस्मिन्नतस्तुर्भुवनानि विश्वाः तस्य नाक्षस्य पदे भूरिवारसनादे मनशीर्यते सनाभिः सनेमि चक्रमजरभुभावृतौत्तानायान् दश युक्ता वहन्ति सूर्यस्य चक्षुरजसहित्यावृतं तस्मिन्नार्पिता भुवनानि विश्वाः सा कन्यानाः सप्तधमाहुरेकजषळिध्यमारुष यो देवजायते तेषामिष्टानि विहितानि नामजस्तात्रिरे जङ्गे विकृतानि रूपशः श्रियस्सती सा उमे पुसा वः पश्य दक्षिणवान्न विचेदन्दा
कवेर्य पुत्र सही माचि गेतयस्ताभिजाना सुपितष्पिता सत अवः परेण परेणावरेण पदावत् संबिभ्रति गौरुधस्ताद सा कद्रीजी कौस्विदम्बरागात् क्वस्वित् सूते न हि यूते अन्धः अवः परेण पितरय्योऽस्यानुवेद परेणावरेण कवियमानः कयः प्रवोचन् देवं मनः कुतोऽधिप्रजातम् ये अर्वाञ्चस्ता उपरा चाहुर्ये पराञ्चस्ता उ अर्वा च आहुः इन्द्रश्च या चक्रधुः सोमतानि धुरा न यक्ता रजोऽसो वहन्ति द्वासो वर्णास योजा सखाया समान वृक्षं परिशशते तयोरन्यः पिपालौ स्वाद्वत्न्यनश्नन्यन्योऽभिचाकषीति यतराजुपर्णामृतस्य भागमनिमेषो विदधाभिस्मरन्ति इनो विश्वस्य भुवनस्य गोपाः समाधीरः पाकमत्राभिवेश यस्मिन्नवृक्षे मद्वदः सुपर्णानि विशन्ते सुवधे चाधि विश्वे तस्येदाहुप्यपालौ स्वाद्वग्रे तन्नो न सद्यप्यतरन्न वेद यद्गायत्रे अधिगायत्र माहि तन्त्रेष्टुवाद्वात्रेष्टुव निरदक्षता यद्वा जगज्जगत्याहितं पदयेत्तद्विदुष्य अमृतत्वमानशुः गायत्रेण प्रतिमिमीतर्कमर्केण सामत्रेष्टुभेन वाकं वाकेन वाकं द्विपदा चतुष्पदाक्षरेण ममिते सप्तवाणीः जगता सिन्धुं दिव्यस्तभा यन्त्रधन्धरे सूर्यं वर्य पश्यत गायत्र्यस्य समधस्य स्राहुस्ततो मह्ना प्ररीरिच महितवा उपह्वये सुधुगान्नेनुमेता सुहस्तो गोधुगतदोहदेनां श्रेष्ठौ सवौ सवितासामिषन्नोभिद्धो कर्मस्तदुष प्रवोचम् हिङ्क्रणपतीव सुपत्नी वसूनावत्समिच्छन्ति मनसाभ्यागात् दुहामश्वेभ्यां पयो अघ्नेयौ सावर्धता महते सौभोगाय गौरमी मे धनुवत्सं मिषन्तां मूर्धानभिङ्कृणोन्मातवाहु सृक्वाणं घर्ममभिवावशानामिमादिवायुं पयोते पयोभिः अयौ सचिङ्गेयेन गौरभिव्रोतामिमादिवायुन्वसनावधिश्रिता सा चित्तिभिर्निः चकारमर्त्यौ विद्युद्भवन्ति प्रदेवौरिमौ हदा अनच्छो ये दुर्गात् जीवं मे च ध्रुवम् अध्यापस्त्यानाम् जीवो मृतस्य जरति स्वधाभिरमृत्यो मृत्येनाशयोनिः अपश्यं गोपामनि मद्यमानमा च परा च पतिभिश्चरन्तम् ससदृजी सविशूजीर्वसानावरीवरति भुवनेष्वन्तः यैञ्चकारनसोऽस्य वेद यैन्ददर्शीर्गन्धस्मात् समाधुर्यो न परिवीतोऽन्दुर्बहु प्रजा निरृतिमाविवेश द्यौर्मे पिता च निदानाभिरत्र बन्धनं मे माता पृथिवी महीयम् उत्तानयोशम्भोर्यो निरन्तरत्रा पिता दुहितर्गर्भमाधात् पृच्छामि तवा परमन्नं पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णश्वस्रेतः पृच्छामि वाच परमव्योम यौ वेदः परो अन्तः पृथिव्या अयज्ञो भुवनस्य नाभिः अयौ सोमो वृष्णश्वस्य रेतो ब्रह्मायौ वाच परमव्योम सप्तार्धगर्भा भुवनस्य रेतो विष्णोस्तिष्ठन्ति प्रदिशा विद्रह्मणि ते धेतिभिर्मनसा देवी पचित परिभुवः परिभुवन्ति विश्वताः न विजानामि यदि वेदमस्मि निण्यसन्नद्धो मनसा जरामि यदा मागं प्रथमचारित स्यादुद्वाजो अश्नवे भागमस्याः अपाङ् प्राङ् अपाङ् प्राङ्ेति स्वधया गृभीतो मृत्यो मृत्येनाशयोनिः ताशश्वन्ताविशुचीनाव्यन्तान्यान्यञ्चक्यर्निचक्यरन्यम् रजोऽक्षरे परमे व्योमन्यस्मिन् देवादिविश्वे निषेदुः यस्तन्नवेद किं रजा करिष्यत्येतद्विदुषै मे समासते सूयवसाद्भगवती भूयातो वयं भगवन्तः स्याम अद्य तृणामग्ने विश्वदानीं पिबशुद्धमूदकमाजरन्ति गौरीर्मीमाय सलिला निदक्षत्येकपदी द्विपदी सा चतुष्पदी
अष्टापदी नवापदी बभूभुषी सहस्राक्षर परमेव्यो मन्न तस्या समुद्राधिभिक्षरन्ति तेन जीवन्ति प्रदिशशतस्रः ततः क्षरन्त्यक्षरं तद्विषमुपजीवति शकमयं धूममारापवश्य विषुवता परहेनावरेण उक्षाणं वृष्णिवञ्जवीरास्तानि धर्माणि प्रथमान्यासन् त्रयः केचिन्न ऋतुधा विचक्षते संवत्सरे वपत एको येषां विश्वमेकोऽभिचष्टेशचिभिर्धराजिरेकस्य ददृशेनरूपम् चत्वारि वाक्परिमिता पदानि तानि विदुरब्राह्मणा ये मनिषुणाः गुहा त्रीणि निहितानि गोयन्ति तुरीयौ वाचो मनुषया वदन्ति इन्द्रं मित्रवरुणमग्निमाहुरतो दिव्यसुपर्णो गुरुतुमान् एकौ सद्विप्रा बहुधा वदन्त्यग्नियमं मातरिश्वानमाहुः कृष्णन्यानभर द्वादश प्रदेशक्रमे कन्त्रीणि नभ्य निगौ दच्चिकेत तस्मिन् साकन्त्रिशतादशङ्गमोऽर्पिता षष्ट्यर्णचलाचलासाः यस्ते स्तनशशयो योमयो भूर्येण विश्वापुषयसि भार्याणि यो रत्नधाव सुविद्य सुदतर सरस्वतितमिह धातवेकः यज्ञेन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदूदकमुच्चैत्यवचाहभिः भूमिं पर्जन्या जिनवन्ति दिवञ्जिनवन्त्यग्नयाः दिव्यौ सुपर्णौ वायसंबृहन्तमपाङ्गर्भं दर्शनमोषधीनाम् अभीपतो वृष्टिभिस्तर्पयन्तौ सरस्वन्दमवसेजो हवीमि अतो देवावन्दुनो यतो विष्णुर्विजक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विजक्रमे त्रेधानि दधे पदं समूढमस्य बाहुसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुरातदं तद्विप्रासो विपन्यवो जाघ्रवांसः समिन्दते विष्णोर्यत्परमं पदम् स्वाधिष्ठया मधिष्ठया पपस्व सोमधारया इन्द्राय पातवे सुतः रक्षोः विश्वचर्षिणरिभयो निमयो हदं दृणासदस्तमासदत वरिबोधात भौमो भविष्ठो वृन्दरहन्दमः परिषाधो मघोनाम् अभ्यर्षमहानां देवानावीतिमन्दसा अभिवाजाम दश्रवाः त्वामच्छाचरामसि ततिदर्थं दिवे दिवे इन्दोत्वेन आशसाः पुनातीते परिसृतौ सोमौ सूर्यस्य दुहिता वारेण शशवदातना समीमणिभिः समर्या गृभणन्ति योषण दशा स्वसारः पार्ये दिवि तमेऽभिनवन्त्यग्रबोधमन्ति वाकुरन्द्रतिं त्रिधातु वारणं मधु अभि ईमवघ्न्या उत जृणन्ति तेन वशिषं सोममिन्द्राय वादवे अस्येदिन्द्रो मदेष्वा विश्वावृद्राणि जिघ्नते शूरो मघाच मोहते पवस्वदे पवीरति पवित्रौ सोमरभ्या इन्दोमिन्द्रो वृषा इन्द्रोमिन्दो वृषावेषा आवच्च स्वमहेप्सुरवृषेन्दोद्युम्नवत्तमः आयोनिन्द्रणसि सदः अधुक्षितप्रियं मधुधारा सुतस्य वेदसाः अपोवसिटसुकृतुः महान्दन्दवामहीरनवापोरशन्ति सिन्धवः यद् गोभिर्वासयिष्यसे समुद्रोऽप्सुमाभिजविष्टं बोधृणो दिवः सोमः पवित्रे अस्मयो अचिक्रदद्वृषारं महान् मित्रोन्ददर्शदः
सौसूर्येण रोचते गिरस्य इन्दौ जोजामर्पृजन्ते अपस्युवाः याभिर्मदाय शुम्भोसे तन्त्वामदाय कृष्व यौलोककृत्नमीमहे तव प्रशसयो महीः अस्मभ्यमिन्दमिन्द्रैर्मध्वपवसुधारजा परजन्यो वृष्टिमाविव घोषा इन्दो नृषास्यस्वसावाजसाहुता आत्मा यज्ञस्य पूर्व्यः एष देवो मरत्यः प्रणवीर्यवदीयति अभिद्रोणान्यासदम् एष देवोऽपिपाकृतोऽद्युभरावसुधावति पवमानोदाभ्यः एष देवोऽपिपन्यभिः पवमानरतायभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्य शूरो यन्निवसतुवभिः पवमानस्य शासति एष देवो रोधरति पवमानो दशस्यति आविष्कृणोति वग्मनम् एष विप्रैरविष्टुतो बोधेवोऽपिगाहते दधत् रत्नानि दाशुषे एष देवोऽभिधावतिरोजावसुधारया पवमानः कनिकरद एष दिवौ व्यासरत्रिरुजास्पृदः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिपवित्रे हर्षति एषौस्य पूर्ववृतो जज्ञानजनयन्निषाः धारया बोधे सुतः सनाच सोमजेशी च पवमानमहेश्रवाः अथानुवस्य संस्कृति सनाज्योति सना स्वार्विश्वाच सोमसौभोगा अथानुवस्य संस्कृति त्वौ सूर्येनाभजतपकृतवातोदिभिः अथानुवस्य संस्कृति तव कृतवातबोधिभिर्जोक्पश्येम सूर्यम् अथानुवस्य संस्कृति अभ्यर्षस्वायतो सोमद्विपर सौरयम् अथानुवस्य संस्कृति अभ्यार्षानपचत हरयो सोमसु शासशिः अथानुवस्य संस्कृति त्वा यज्ञैरविवृधनं पवमानविद्रह्मणि अथानुवस्य संस्कृति रैन्दश्चित्रमश्विनैन्दोऽभिश्वायुमाभरा अथानुवस्य संस्कृति समिद्धो विश्वतस्पते पवोमानविराजति रीणन्वृषाघनिकृतत तनूनपाद्वोमानशृङ्गेशानोर्जति अन्तरिक्षणरारजत इळेऽन्यपोमनुराजमान मधुर्धारा विरोजसा बरेः प्राचीनमोजसा पवोमानस्तृणहरीः देवेषु देवैयते उदातैरजृहृदे बृहद्वारो देवीरण्यैः पवोमानेन दृष्टोदाः सुशिल्पे बृहदीमहि पवोमानो वृषण्यति नक्तो शासा न दर्शते उभा देवान्द्रियक्षसा हुतारादयव्या उवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वती रामहि इमन्नो यज्ञमागमन्ति सुरो देवी सुपेशसः दष्टारमग्रजाङ्गोपां पूरो यावानमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमान प्रजापतिः वनस्पतिं पवमानमधवासमङ्गिधारया सहस्रवल्शवरीतं राजमारभिरण्यं विश्वे देवा स्वाहा कृतिं पवमानस्यागता वायुर्बृहस्पतिसूर्योऽग्निरिन्द्रस्य जोषसः मन्द्रया सोमधारया वृषा भुवसुदेवयुः अव्योवारेष्वस्मयुः अभित्यं मद्यं मदविन्दविन्द्र इतिक्षरा अभित्यं भूरभिवाजो नर्वदः अभित्यं भूरभिमदौ सुवानोर्षपवित्रः अभिवाजमुतश्रवाः अनद्रप्सास इन्दवापो न प्रभतासरन् पुनानाइन्द्रमाशदा यमत्यव्याजनं मृजन्त्योषोणदशा वने क्रीडन्तमत्यभिं तङ्गोभिर्वशरणवृसंमदाय देवीदये सुदम्बराय सौसृजा देवो देवाय धारयेन्द्राय बोधे सुधः पयो यदजीपयद आत्मा यज्ञसर्वभ्यः सुष्वाणभवदे सुधः प्रत्ननिवादिकाव्यम् एवा पुनानैन्द्रनिर्मदं मदिष्टवीदये गुहाचिद्दिशे गिराः असर्ग्रमिन्दवः पथाथरमन्द्रतस्य सुश्रियाः विधान अस्य योजनं प्रधारबुद्धो क्रियो बहिरपोविगाते हविर्हविष्यमञ्जाः प्रयुजो वाचो अग्र्यो वृषाव जगद्वने सदमाभिसत्योधवरः पर्यत्काव्या कवेनुर्मणावसानोर्षति स्वरौ वाजी शीर्षासति पवमनोभिस्मृतो विश्वराजेव सीदति यदि मृणन्ति वेदसाः अव्यो वारे परिप्रहरणेषु सीदति रेभो वनुष्यते मदि स वायुमिन्द्रमश्विना सा कपने न गच्छति रणायोऽस्य धर्मभिः आमित्रावरुणा भगं मध्वपवन्दूर्मयाः विधान अस्य यक्मभिः अस्मभ्यौ रोदसीरयं मध्वो वाचस्तदातये श्रवो वसूनि सञ्जीतम् एते सोमाभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तोऽस्य वीर्यं पुना न सशमुषतो गच्छन्तो वायुमश्विनाः तेनोदान्तस्य वीर्यम् इन्द्रस्य सोमराधसे पुना नोहार्दिचोदया हृदस्य योनिमासुदं मृजन्ति त्वादशक्षपो हिन्वन्ति सप्तधीतयाः अनुव्यप्रामादिषुः देवेभ्यस्तुमदायकौ सुरोजानमतिमेषयाः स
संगोभिर्वाजयामसे पुनान कलशेष्वस्त्राण्यरशो हरिः परिगव्यान्यव्यता मघो न आप भस्मनोजो हि विश्वापद्विषाः इन्दो सकायमावेशा वृष्टिन्दिवः प्रसरद्यम्नम्ब्रोजि व्याधि सहो न सोमृत्सुताः रजक्षसन्द्वमयमिन्द्रपीतौ स्वर्विदम् भक्षिमहि प्रजामिषम् परिप्रयाति वक्कजवकविर्वयासिनत्योर्हितः सुवानुयाति कविक्रतुः प्रप्रक्षयायमन्यस्य जनाय जिष्ठोऽद्रहे विहित्यर्षचनिष्ठया स सुनुर्मातरा शुचिरजा दोजादेव रोचयत महान्महीरुतावृथाः स सप्तधीतिभिरेतो न धियो अजिन्दद्रुहाः या एकमक्षिवाभृदुः ताभिनन्दमश्रुतमहेवानमादोधुः इन्दुमिन्द्रदभव्रते अभिवन्यरमर्द सप्तपशति वावहिः कृभिर्दवीरोद्रपयत अवाकल्पे च नपुमसुमाहुसिसोमयोध्याः तानि पुनानिजङ्गनः नूरव्यस्य नवीयसे सूक्ताय सदैवधा प्रत्नभद्रोजयारुचाः पवमानमहिजरवो गामश्वौरासिभिरपत सनामेधाजनाः स्वाः प्रस्वानजोर्दाय वारवन्दनश्रवस्य वाः सोमाजोराय अक्रमुः हिन्वानासुरथाय वदधनमृगभस्योः भरासकारिणामिव राजानोन्न प्रजद्भिः सोमासोकोभिरञ्जते यज्ञोन सप्तधातृभिः परिसुवानास इन्दवोमदाय बर्हणागिरा सुधारषन्धिधारया आपानसो विभसवतो जनन्दौषसोभगम् सूरा अण्वविदन्वते अपद्वारामदीनां रत्नारण्यवन्दिकारवाः कृष्णहरसायवाः समीचीना स सदेवतारसप्तजामयः पदमेकस विभ्रतः नाभानाभिन्नादते चक्षुश्चित् सूर्यसचाः कवेरपत्यमादुहे अभिप्रियादिवस्पदमध्वर्योभिर्ग्वाहितं सूरः पशिति चक्षसा उपासमेवायतनारः पवमानयेन्दवे अभिदेवा वियक्षते अभिते मधुना पयोधरौ वणिशिचरयुः देवं देवाय देवयो स नः पवस्वशङ्गभयशञ्जनाय शमर्वते शौराजन्नौषधेभ्यः बभ्रवेणुस्वतवसिरणाय दिविस्पृशे सोमाय काथमर्जिता हस्तच्युतेभिरद्रिभिसुतौ सोमं मुनीतरा वदावता वदामधु नमसेदुपसेद्नितभिश्रीणीतरा इन्दुमिन्द्रे दधादना अमितराः विचर्षणिः पवस्व सोमशङ्गवे देवेभ्यो नृकामकृत इन्द्राय सोमपादाभ्यमदाय परिशिच्यसे मनश्शन्मनयसस्बुधिः उवमनसवीर्यौरयु सोमरीनः इन्दविन्द्रेण नयुजा सोमासुरगमिन्दवस्तुतारुतसुदने इन्द्राय मधुमत्तमाः अभिप्रानुषतगवो वत्सन्नमात्राः इन्द्रसोमस्य भीतये मदच्युत्क्षेजादने सिन्धोरुरुमाविपशित सोमो गौरीयधिश्रितः दिवो नाभाव्यक्षणो व्योवरे महीयते सोमयसुकृतः कविः यः सोमः कलशेष्वावन्तः पवित्राहीतः तमिन्दुः परिषस्वजे प्रवाचमिन्दुरिषसमुद्रस्य देवीटपि हिन्वन्कोशं मधुषितं नित्यस्तोत्रो वनस्पतिर्थि नामन्तः स बर्धुगाः हिन्वानो मानुषा युगा अभिप्रियादिवस्पदा सोमो हिन्वानोर्षति विप्रस्य धारया कविः आपोपमानधाय रजयसहस्रवर्जसम् असमे इन्दो स्वभाभुवम्
शुक्लां वरदरं देवं शशिवर्णं चतुरभुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवेव सरस्वतीं चैव ततो जयमुदीरयेत् व्यासं वसिष्ठनवतारं शक्तेः पौत्रमकल्मषं पराशरात्मजौ वन्दे शुकदादन्नवोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वय ब्रह्मविदये वासिष्ठाय नमो नमः अचतुर्वदनो ब्रह्म द्विबाहुरपरोहरिः अभाल्लोचनशम्भुर्भगवान् बादरायणः यस्य स्मरणमात्रेण जनमसौ सारबन्धनात् नमस्तस्मै विष्णवे प्रभविष्णवे वैशम्भाय न उवाच नमः समस्तभूतानामाधिभूताय भूप्रते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्भाय न उवाच श्रुत्वा धर्माणि शेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरवाच किमेकं दैवतं लोके किं वाप्येकं परायणं त्वन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवा शुभं को धर्मस्सर्वधर्माणां भवतः परमो मदः किञ्चपन्मुच्यते जन्तुर्जन्मसौ सारबन्धनाद् भीष्म उवाच जगत्प्रभुं देवदेवमनन्दं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्जयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुमन्नमस्यौस्य यजमानस्तमेव च अनादिनिर्णं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुमन्नित्यं सर्वदुःखादिको भवेद् ब्रह्मण्यौ सर्वधर्मद्यं लोकानां कीर्तिवर्धनं लोकनाथं महदभूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षौ सवैरचेन्द्रस्तदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं पवित्राणां पवित्रय्यो मङ्गलानां च मङ्गलं देवतं दैवतानां च भूतानायो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियोगागमे यस्म्यौश्च पुनरेयान्ते पुनरेव योगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणुपापभयापहम् यानि नामानि गुणानि विख्यातानि महात्मनः ऋषभिः परिगीतानि तामि वक्ष्यामि भूतये ऋषिर्नाम्ना सहस्रस्य वेदोव्यासो महामुनिः छन्दोऽनुष्टुप्तदादेवो भगवान् देवकीसुतः विष्णुं जिष्णुं महाविष्णुं ब्रह्मविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् वासुदेवाय ॐ विष्णुं विष्णुर्वषट्कारो भूतभुविभवत्प्रभुः भूतकृद्भूतप्रद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविधान्नेता प्रधानपुरुषेश्वरः नारशिवोपश्रीमान् केशवः पुरुषोत्तमः सर्वश्शर्वश्वस्ताणिर्भूतादिर्निरव्ययः संभवो भावनो भरता प्रभव प्रभुरेश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महात्मनः अनादिन्द्रदाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मनप्रभुः विश्वकर्मा मनस्वष्टा सविष्टस्त विरोध्रुवः अग्राय शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभो दस्त्रिकगुब्धाम पवित्रं मङ्गलं वरम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीधनवे मेधावे विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः असंवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वाधिरचितः
पुरुषा गभिर्मेयात्मा सर्वयोग विनश्रुतः वसुर्भसुमना सत्यस्समात्मा संमिदस्समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्र बहुजरा बभ्रर्विश्वयोनिशुचिश्रवाः अमृतशाश्वतस्ताणुर्वरारोहो महादपाः सर्वगः सर्वेदभानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णुर्वोजनं भोक्ता जैष्णुर्जगदादिजः अदघो विजयोजयता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्राहुषरमोघ शुचिरर्जितः अतीन्द्रसङ्ग्रहसर्गो धृतात्मा नियमो यमः वैद्यो वैद्यसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो भुश्रीमान्न मे यात्मा महाधिर्दृग महेश्वासो महीभरता श्रीनिवास सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिरदं नोहंसः सुपूर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभ प्रजापतिः अमृत्यस्रग्रसिंह सन्दाता सन्निमान् शिरः अजो दुर्मर्षणशासा विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रगभे वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपाद आवर्धनो निवृत्तात्मा सुवृतसम्प्रमर्दनः अहस्सौवर्धकोवह्नीरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतस्साधुर्जन्नुर्नारायणो नरः असङ्घेयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धिसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपरमा वृषोदनः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्ध्रो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्